मध्यायम विभूति विभूतिग श्री भगवान भगवान्नवाचा भूय एव महाभागो शृणु मे परमम्बच यत्तेहं प्रीयमानाय वक्ष्यामि हितकाम्यया न मे विदुक्सुरगनात् प्रभवं न मघर्षयग अहमादर् मादिर्हि देवानां महर्षीणां च सर्वजग व्यो मां जमनादीञ्च वेदिलोहमहेश्वरम् असम्मोढत्समत्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोह क्षमास ्यं धमत्समग सुखं दुःखं भवो बहु भयं च भयमेव च अहिंसा समदा दुष्टिस्तपो दानं यचो यच भवन्ति भावा भूतानां मत्त एव पृथक्विधाः मगशयत् शब्दपूर्वी सत्वारो मनवस्तता मद्भावा मनसा मानसा जाता येषां लोग हि माप्रजाः एतां विभूतिं योगञ्च मम यो वेति तत्त्वतः सोऽभिकम्बेन योगेन युज्यते नात्र संशयग अगं सर्वस्य प्रभो मत्तक् सर्व प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विता मच्चित्ता मत्कथप्राणा बोधयन्तः परस्परं कथयन्तच्छ मां नित्यं दुष्यन्ति चरमन्ति तिचर। च दे देषां सततयुक्तानां भजतां प्रीतिपूर्वकं तदामि बुद्धियोगं तं येन मापुभयान्ति ते देशामि वाणुकं पार्थ पार्थमहमज्ञानदन्दम नाचयां व्यात्मभावस्थो ज्ञानदीपेन भास्वताम् अर्जुनो वाच परं ब्रह्म परं ताम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमातिदेवमजं विभुम् आहुस्त्वां ऋषयक् सर्वे देवश्रीर्नारदस्तथासितो देवसो देवलो व्यास स्वयं चैव प्रवीष्मि सर्वमेद ऋतमन्ये यन्मां ल वतसि के चव ते भगवन् व्यक्तिं दानवाः स्वयमेवात्मनात्मानं वेतत्वं पुरुषोत्तम भूतभावनभूते च शेषेण वक्तुमर्हस्यशेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकानिमांस्त्वं व्याप्य या तिष्ठसि ततं विद्यामहं योगिन् स्वां सदा परिचिन्तयन् केषु केषु च भावेषु सिन्त्योऽसि बहवन्मय विस्तरेनात्मनो योगं विभूदिं च जनात्तनं भूयः कदयदृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभावानुवाचा हन्त मे हन्त ते कथमिष्यामि दिव्या ह्यात्मविभूतय प्राधान्यदग्गुरुश्रेष्ठ नास्त्यन्तो विस् विस्तरस्य मे अगमात्मा कुटाके च सर्वभूदासय स्थिताः अगमादिच्छमत्यं भूताना मन्त एव च आदित्यानामहं विष्णोर्ज्योतिषां रविरं चुमान् मरीचिर्मरुदामस्मि नक्षत्राणामहं सचि वेदानां सामवेदोऽस्मि देवानामस्मि वासवह इन्द्रियाणां मनच्चास्मि भूतानामस्मि चेतना रुद्राणां सङ्करचास्मि विद्वेषो वसूनां भावगच्छास्मि मेरुक्सिखरिनामकं प्रोदसाञ्च मुख्यं मां विद्धि पार्थबृहस्पतिं सेनानीनामहं स्कन्धक् सरसामस्मि सागरः महर्षीणां भृगरहं किरामस्म्येहमक्षरं यज्ञानां च वयज्ञोऽस्मि स्थावराणां किमालयः अश्वद्दक् देवर्षीणां च नारदः गन्धर्वाणां चित्ररथक्सिद्धानां कपिलो मुनिः उच्चैः स्रवसमज्वानां विद्धि मां विद्धिमामृतोद्भवम् ऐरावधं गजेन्द्राणां न नरणाञ्चनरातिभम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनच्चास्मि कन्धर्भ सर्पानामस्मि वासुकिः अनन्त नागानां वरुणो यातसामघम् पितॄणामर्यमाचास्मि यमक् संयमतामघं प्रह्लादच्चास्मि दैत्यानां कालः कलयतामघं मृकाणां च मृकेन्द्रोऽहं वैनदे यक्षभक्षिणां भवनभवदामस्मि रामसहस्रभृतामघं श्रोदसामस्मि स्रोदसामस्मि जाह्नवी सर्गाणामादिरन्धच्च मत्यं चैवाकमर्जुन अध्यात्मविद्याविद्यानां वादक् प्रवततामहम् अक्षराणां मकारोऽस्मि द्वन्द्वकत् सा द्वन्द्वक्सा मासिकस्य च अगमिवाक्षयः कालो दाताहं विश्वतोमुखः कीर्तिः श्रीर्वाक्च नारीणां स्मृतिर्मेधादृदिक्ष्मा मृगत् साम तथा साम्नान् गायत्री चन्तसामघं मासानां मार्गश्रीशोकं ऋतूनां कुसुमाकरः द्यूतञ्चलयतामस्मि तेजस तेजस्तेजस्वि नामकं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वपदामघम् वृष्णीनां वासुदेव पाण्डवानां धनञ्जयनं मुनीनामप्यहं व्यास कवीनामुचना कविः खण्डोतमयतामस्मि नीधिरश्मिजिहीक्षतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामकं सर्वभूतानां बीजं ततकमर्जुन न तदस्ति विना यत्स्यान्मया भूतं सराचरं नाम मम दिव्यानां विभूतीनां परन्तप एषदुदेश तत् प्रोक्तो विभूते यद्यद् बुभुधिसत्त्वं श्रीमतोर्जितमेव वा तत्तदेवावगच्छ त्वं मम ते जों च संभवम् अथवा बहुनैतेन किवार्जुनं विष्टप्याकमिदं कृत्स्नमेकांशेन स्थितो जगतु इति श्रीमद्भगवद्गीता सुपनिषत् सुब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः